देवी नत्वा आगच्छन्तु, वयं भव्यम् इमं राजप्रासादं द्रक्ष्यामः। तत्पूर्वं भोजनं भवेत्। तत्र सम्पूर्ण भोजनस्थालिका अस्ति। किमपि अन्यत् इच्छन्ति चेत् अत्रस्थां मिसळ नाम मिश्रणं तु जगति प्रसिद्धम्। इतोपि जिल्बी, बासुन्दी, दधि तक्रं यद्यत् इच्छन्ति तत्तत् मनसोक्तं गृह्णन्तु। सायंकाले मनोविनोदाय वयं रङ्काळा तडागं गच्छामः। कियान् विस्तीर्णः तडागः खलु। सः पन्हाळाशैलः विलसति। तत्र ज्योतिबा देवस्थानम् अस्ति। तत्रैव विश्रामः भवेत्। श्वः खिद्रापुर मन्दिरं द्रष्टव्यमस्ति। इतोपि बहु किमपि दृष्ट्वा अनन्तरं गमनात् पूर्वम् एतम् अलङ्कारं कोल्हापुरी साज क्रीत्वा एव गच्छन्तु। मम प्रियभगिनीनां कृते कथयन्तु अभिमानेन सर्वान् यत् मया महाराष्ट्रस्य सर्वथा समृद्धं सम्पन्नं स्थानं दृष्टम्। शुभं भवतु।